श्री स्वामी समर्थ. ओम नमो भगवते वासुदेवाय नमः. ओम नमो भगवते वासुदेवाय नमः. ओम नमो भगवते वासुदेवाय नमः. ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. ओम महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्. श्री विष्णु सहस्रनाम स्तोत्रम्. श्री गणेशाय नमः. यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते. नमस्तस्मै विष्णवे प्रभविष्णवे. नमः समस्तभूतानां आदिभूताय भूभृते एकरूपाय विष्णवे प्रभविष्णवे. वैशम्पायन उवाच. श्रुत्वा धर्मान् शेषनपावनान् पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषतः. युधिष्ठिर उवाच. किमेकं दैवतं लोके किं वाप्येकं परायणं सुगन्धकं कमलचन्दः प्राप्नुर्यो मानवाः शुभान्. को धर्मः सर्वधर्माणां भवतः परमो मतः. किं च वन्दुर्जते जन्तुर्जन्म संसारबन्धनात्. विष्णुवाच. जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषः तथोत्थितः. तमेव चार्चयामि नित्यं भक्त्या पुरुषमव्ययम्. ध्याये सुवर्णमयस्य च यजमानसमेव च. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं. लोकाध्यक्षं सुवर्णनित्यं सर्वदुःखादिको भवेत्. ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं. लोकनाथं महद्भूतं सर्वभूतभवद्भवम्. एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः. यद्भक्त्या पुण्डरीकाक्षं स्तवैर्जनः सदा. परमं यो महत्तेज परमं यो महत्तपः. परमं यो महद्ब्रह्म परमं यो परायणं. पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं. दैवतं देवतानां च भूतानां यो वै पिता. यत् सर्वाणि भूतानि भवन्त्यादियुगागमे. यस्मिंश्च प्रलयं यान्ति पुनरेव योगक्षयः. तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु. पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः. ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये. ऋषीणां सहस्रस्य वेदव्यासमहामुनिः छन्दोनिष्ठुः तथा देवो भगवान् देवकीसुतः. ॐ विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम्. अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमम्. अथ ध्यानम्. ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं. विश्वाधारं गगनसदृशं मेघवर्णं शुभांगां. लक्ष्मीकान्तं कमलनयनं योगिविरधानगम्यं. वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं.